हरिः ॐ महा ॐ अपवित्र पवित्र वा सर्वावस्थागतव्या पुण्डरीकाक्षाय स्वायाविन्द्रास्य च हि ॐ पुण्डरीकाक्षाय नाथो पुण्डरीकाक्षाय नाथो भगवान् पुण्डरीकाक्षाय नाथो ॐ अपशर्वन्तु ते भूता भूसस्ताय भूता विघ्नकर्तार्येण सन्तोषिवाक्यापक्रामन्त भूतानि पिशाचाम् सर्वेषां रोदना पूजा कर्मं समारवेतः ब्रह्मकर्मं समारवेतः। ॐ श्रेयासनमन्त्रश्चः मेर्विष्टः आसने विनियोगः। ॐ लं पृथिवे नमः आधारशक्त्यै नमः। मावद्रे पवित्रं कुरु चासनं भगवान् विष्णु मङ्गलं गणतया मङ्गलं पुण्डरीकाक्षाय भवः। ॐ गङ्गे चैव चैव गोदावरी सरस्वती जय सिन्धु कावेरी जलेऽस्मिन् सिद्धौ कुरुः ब्रह्माण्डे येन मेन सकला व्याप्ति भवेत् जन्मनि जन्मनः। ॐ दीपनाथ भैरवाय नमः प्रदक्षदेवाय नमः धूपपात्राय नमः। ॐ शुभं भवतु कल्याणम् आरोग्यं सुखसम्पदाम् प्रकाशाय दीपज्योते नमस्तुते कर्मसाक्षिणे दीपनाथ भैरवाय नमः। करकलित कपालय कुण्डली दण्डपाणि व्यालयज्ञोपविते करुत शमेशपर्या विघ्न विच्छेदहेतु जयति पटुगुनाथ दीपनाथ भैरवाय नमः प्रदक्षदेवाय नमः धूपपात्राय नमो एष गन्धं समर्पयामि तानि स्थानि मानि पुष्पाणि समर्पयामि। दीपनाथ भैरवाय नमो नमः। सूर्यनारायण नमः। ॐ ऐश्वर्य सहस्रांशो अनुपम मा भक्ता ग्रेर्घ्यं दिवाकरमा कृष्णेन सा वर्तमानो निवेशन्न सविरात देवयाति पुराणि वशन्नः कालिङ्गदेशवरक्तवर्णं यः गच्छामि यः तिष्ठां यावत् पूजां करिष्यामि तावत् तं सन्निधौ वरदो भवः। स्वस्ति वाचन कुर्यातः। ॐ स्वस्ति स्वस्ति सर्वाः स्वस्ति नः भूखा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः तेनो बृहस्पतिर्दधातु। ॐ पायः पृथिव्यां पाय औषधे गोपायो देव्यन्तरिक्षे पायो राः वायस्पतेः प्रदिशः सन्तमयं मः। ॐ विष्णोराराटमर्षे विष्णो सन्वदरैस्तौ सूर्यसे विष्णो द्रवोषे वैष्णवमर्षे विष्णवे त्वाः अग्निर्दैवता वातो दैवता सूर्यो दैवता दैवता वशवो दैवता रुद्रा दैवता दैवता मरुतो दैवता विश्वे दैवा दैवता वातेन्द्रो दैवता वरुणो दैवता द्यः शान्ति अन्तरिक्षगुं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगुं शान्तिः शान्ति क्षमा शान्तिरेधि। ॐ विश्वानि दैवशविदधुरितानि पराशुभं तन्न अशुभः। ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे नां त्वा निधिपतिगुं हवामहे वशोर्मम अहमजानि गर्वतम त्वमजासि गर्वतम मः वे अम्बिके अम्बालिके नमानयति कशनः सुभद्रिकां कां पेलवासनिं ॐ शान्ति तदुपतस्य तदवति दूरङ्गमं ज्योतिगां ज्योतिरेक तन्मे मनः शिवसङ्कल्पमस्तु। विषवानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्न आशुभः। ॐ शान्तिः ॐ शान्तिः शान्तिः सुशान्तिर्भवतु सर्वा अरिष्टशान्तिर्भवतु। ध्यानम् आवाहनं समर्पयामि नमो नमः। ॐ श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सचीपुरन्द्राभ्यां नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो पितृभ्यो नमः। एतत् प्रधान देवता श्री महाकालिकाय नमः। श्री महालक्ष्म्यै नमः। श्री महासरस्वत्यै नमः। हृद्यबुद्धिसहिताय श्रीमन्महागणाधिपतये नमो नमः। ॐ सुमुखस्य गदन्तस्य कपिलोगजकर्णकः लम्बोदरस्य विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे च विघ्नस्तस्य न जायते। शुक्लां वरदनं विष्णुं सतिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यासुरासुरः सर्वविघ्नहरः तस्मै श्रीगणाधिपतये नमः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयोर्भूति ध्रुवानीतिमतिर्मम। अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं। समृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं वरिं। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरे। तदेव लग्नं सुदिग्नं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपतये गिरुगां स्मरामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरी नारायणी नमोस्तुते। बोल गजानंद महाराज की जय हो। तत्संकल्पं कुर्यातः। ओम हरे ओम महा ओम विष्णवे नमो नमः। ओम विष्णवे नमो नमः। ओम विष्णवे नमो नमः। ओम विष्णुर्विष्णु विष्णु नमः तत्सत्परमात्मने पुराण पुरुषोत्तमस्य श्रीमद्भागवतो महापुरुषस्य विष्णोराज्ञः पर्वतमानस्य अद्य श्री ब्राह्मणो द्वितीय प्रारधे श्री श्वेतवारः कल्पे वैवस्वत मनवन्तरे अष्टाविंशत्तमे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भारतखण्डे भारतवर्षे आर्यावातान्तर्गते हिमवत्पर्वतेकदेशे केदारखण्डबद्रिकाश्रमान्तर्गते अलकनन्दा मन्दाकिनी मध्ये सरस्वत्याः पुण्यतटे इह स्थाने सिद्धपीठ कालिका क्षेत्रे कालीमठ नाम स्थाने बौद्धावतारे वर्तमाने कालयुक्त नाम संवत्सरे अद्य दिवसे सूर्य दक्षिणायणे मासोत्तमे महामंगल्यप्रदे उत्तमे शुभे आश्विन मासे शुक्ल पक्षांतर्गते नवरात्र पक्षे महाअष्टम्यां महाप्रमण्यां तिथौ सूर्य चंद्र भौम बुध गुरु शुक्र शनि राहु केतु अमुक अमुक शुभ राशि शुभ ग्रह शुभ स्थानेषु सत्सु एवं ग्रह गुण विशिष्टायां मम यजमानस्य काश्यप गोत्रोत्पन्नोऽहं मुकुल अरोराजी ब्रह्मणः तत् सकुटुम्ब सपरिवारस्य कौंस गोत्रोत्पन्नोऽहं आश्विज माल्याजी ब्रह्मणः तत् सकुटुम्ब सपरिवारस्य कौंस गोत्रोत्पन्नोऽहं जसलीन बाबा नाम्ने जन्म अमुराशोत्पन्नोऽहं घृत कौशिक गोत्रोत्पन्नोऽहं चंद्रशेखर मिश्राजी तस्य सकुटुम्ब सपरिवारस्य सांडिल्य गोत्रोत्पन्नोऽहं किंग सुख घोष नामोऽहं जन्म सदस्य कुटुंब सपरिवारस्य सांडिल्य गोत्रोत्पन्नोऽहं श्रद्धा जय सिंह नामोऽहं तदस्य कुटुंब सपरिवारस्य सांडिल्य गोत्रोत्पन्नोऽहं बिहान घोष जी ब्रह्मणः तदस्य कुटुंब सपरिवारस्य सांडिल्य गोत्रोत्पन्नोऽहं कौस्तभ घोष जी ब्रह्मणः तदस्य कुटुंब सपरिवारस्य सांडिल्य गोत्रोत्पन्नोऽहं कमल कुमार घोष जी ब्रह्मणः तस्य कुटुंब सपरिवारस्य सांडिल्य गोत्रोत्पन्नोऽहं मनीषा घोष नाम्नः तस्य कुटुंब सपरिवारस्य क्षम्यवान गोत्रोत्पन्नोऽहं अमृतलाल खंडेडियाजी ब्रह्मणः तद सकुटुंब सपरिवारस्य काश्यप गोत्रोत्पन्नोऽहं सौरभ नेल्लूरजी ब्रह्मणः तद सकुटुंब सपरिवारस्य अब गोत्रोत्पन्नोऽहं गोत्रोत्पन्नोऽहं भीमा नामा निखिल जी ब्रह्मणः तस्य सकुटुंब सपरिवारस्य हिंदुवनकर गोत्रोत्पन्नोऽहं तारक जयंती लाल जुंडालाजी तस्य सकुटुंब सपरिवारस्य घृत कौशिक गोत्रोत्पन्नोऽहं चंद्रशेखर मिश्राजी ब्रह्मणः तस्य सकुटुंब सपरिवारस्य भारद्वाज गोत्रोत्पन्नोऽहं विजय सिंह रावत जी ब्रह्मणः तस्य सकुटुंब सपरिवारस्य जार गोत्रोत्पन्नोऽहं विशाल कुलश्रेष्ठ जी ब्रह्मणः तस्य सकुटुंब सपरिवारस्य कश्यप गोत्रोत्पन्नोऽहं। प्रिया श्रीवासवजी वर्मणः तस्य सकुटुम्ब सपरिवारस्य जार गोत्रोत्पन्नोऽहं विवेक कुलश्रेष्ठ जी वर्मणः तस्य कुटुम्ब सपरिवारस्य जार गोत्रोत्पन्नोऽहं आज्ञा कुलश्रेष्ठ जी वर्मणः तद सकुटुम्ब सपरिवारस्य जार गोत्रोत्पन्नोऽहं शशिकांत कुलश्रेष्ठ जी वर्मणः तस्य कुटुम्ब सपरिवारस्य काश्यप गोत्रोत्पन्नोऽहं प्रतिभा कुलश्रेष्ठ नाम्नि तस्य सकुटुम्ब सपरिवारस्य गौतम गोत्रोत्पन्नोऽहं संदीप चौबे जी ब्रह्मणः तद सकुटुम्ब सपरिवारस्य काश्यप गोत्रोत्पन्नोऽहं श्रद्धा दासंगले नाम्नः तस्य कुटुम्ब सपरिवारस्य वशिष्ठ मित्र कौंडिल्य गोत्रोत्पन्नोऽहं शीतल कामत नाम्निः तस्य कुटुम्ब सपरिवारस्य गौतमस्य गोत्रोत्पन्नोऽहं अजय कुमार पटनायक जी ब्रह्मणः तद सकुटुम्ब सपरिवारस्य गौतमस्य गोत्रोत्पन्नोऽहं लीलारानी पटनायक जी ब्रह्मणः तस्य कुटुम्ब सपरिवारस्य लीना रानी पटनायक तस्य कुटुम्ब सपरिवारस्य गौतमस्य गोत्रोत्पन्नोऽहं अनिकिता पटनायक नाम्निः तस्य कुटुम्ब सपरिवारस्य गौतमस्य गोत्रोत्पन्नोऽहं अमिया कुमार पटनायक जी ब्रह्मणः तस्य कुटुम्ब सपरिवारस्य कौशल गोत्रोत्पन्नोऽहं ऋतिका खोसला नाम्निः तस्य जन्म मूल नक्षत्रे तस्य चंद्रराशि धनुराशोत्पन्नोऽहं कश्यप गोत्रोत्पन्नोऽहं श्रीमान दिनेश प्रसाद सिन्हा जी वर्मणः तत् सकुटुम्ब सपरिवारस्य कश्यप गोत्रोत्पन्नोऽहं दीपांशु जी वर्मणः तत् कुटुम्ब सपरिवारस्य कश्यप गोत्रोत्पन्नोऽहं ऋचा नाम्निः तत् कुटुम्ब सपरिवारस्य कश्यप गोत्रोत्पन्नोऽहं युवान सिंह जी वर्मणः तत् सकुटुम्ब सपरिवारस्य काश्यप गोत्रोत्पन्नोऽहं अलायसा सिंह नाम्नि देव्याः तस्य कुटुम्ब सपरिवारस्य शिवा गोत्रोत्पन्नोऽहं SL Mohan जी वर्मणः तस्य सकुटुम्ब सपरिवारस्य शिवा गोत्रोत्पन्नोऽहं तिरुमालादेवी नाम्निः तस्य सकुटुम्ब सपरिवारस्य शिवा गोत्रोत्पन्नोऽहं बृहंत मोहन जी वर्मणः तस्य कुटुम्ब सपरिवारस्य काश्यप गोत्रोत्पन्नोऽहं पंकज छगन भुजबल नामोऽहं तस्य कुटुम्ब सपरिवारस्य काश्यप गोत्रोत्पन्नोऽहं मीना छगल भुजबल नामोऽहं तस्य कुटुम्ब सपरिवारस्य हड़ाऊ गोत्रोत्पन्नोऽहं आशीष देवांगन जी ब्रह्मणः तस्य कुटुम्ब सपरिवारस्य हड़ाऊ गोत्रोत्पन्नोऽहं टेकराम देवांगन जी ब्रह्मणः तस्य कुटुम्ब सपरिवारस्य हड़ाऊ गोत्रोत्पन्नोऽहं सुशीला देवांगन नाम्निः तस्य कुटुम्ब सपरिवारस्य बाराबुदिया गोत्रोत्पन्नोऽहं दिव्या देवांगन नाम्निः सकुटुम्ब सपरिवारस्य कश्यप गोत्रोत्पन्नोऽहं श्री संजीव कट्टरमल जी ब्रह्मणः जन्म अमकराशोत्पन्नोऽहं तस्य उत्तर भाद्रपदा नक्षत्रः तस्य कुटुम्ब सपरिवारस्य काश्यप गोत्रोत्पन्नोऽहं श्रीमती ज्योति साहनी नाम्नी दिव्याः तस्य कुटुम्ब सपरिवारस्य उत्तराषाढ़ा नाम नक्षत्रे तस्य सकुटुम्ब सपरिवारस्य वीरवंश गोत्रोत्पन्नोऽहं श्री हरीश साहनी जी ब्रह्मणः तस्य कुटुम्ब सपरिवारस्य वीरवंश गोत्रोत्पन्नोऽहं श्रीमती मीना साहनी नाम्निः तस्य कुटुम्ब सपरिवारस्य काश्यप गोत्रोत्पन्नोऽहं श्री दीपक गुप्त जी गुप्ताहं तस्य सकुटुम्ब सपरिवारस्य मूर्तकल्य गोत्रोत्पन्नोऽहं मोद्गल्य गोत्रोत्पन्नोऽहं सार्दिक धरा सार्निक धरा नामोऽहं तस्य सकुटुम्ब सपरिवारस्य जन्म मेष राशि प्रारंभकः मीन राशि पर्यन्तकः श्रुते स्मृते पुराणोक्त फल प्राप्त्यर्थं प्राप्त लक्ष्मी प्राप्त्यर्थं चिरकाल लक्ष्मी संरक्षणार्थं दैहिक दैविक भौतिक ताप जरा पीड़ा अल्प मृत्यु परिहार द्वारा त्रिविध तापोपशमनार्थं समस्त आदि दैविक आदि भौतिक आध्यात्मिकोतः त्रिविध तापोन्मूलाय समस्त दुर्ग्रह दुर्विपाक दुशकुन रोग दुख दारिद्र क्लेश दूरीकरणार्थ हेतवे समस्त सुख ऐश्वर्य मंगल लक्ष्मी समृद्धि कामना हेतवे भगवती महाकाली महालक्ष्मी महासरस्वती प्रसन्नता सिद्ध्यर्थम सूर्यादि नवग्रह देवता प्रसन्नता सिद्ध्यर्थम इंद्रादि 10 दिक्पाल देवता पंचलोकपाल देवता प्रसन्नता सिद्ध्यर्थम ऐं ह्रीं क्लीं तृणाद्विकाशक्ति पूजन कश्यप गोत्र ब्राह्मण द्वारा कर्माहं करिष्ये। गणपति चरणारविन्दयोः संकल्पं सिद्धिरस्तु। जज्जाग्रतो दूरमुदति देव तदो सुप्तस्य तदेवेति दूरंगमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ओम हरे ओम श्रीमन् महागणाधिपतये नमो। हे रंब तुमे ये अंबिके त्र्यंबकात्मज सिद्धि बुद्धि प्रदेतक्ष लक्ष्य लाभ पितो पितो नागस्य नागहारत्वं गणराज चतुर्भुजं भूषित स्वायुधे दिव्ये पाशांकुश परस्वते श्रीमन् महागणाधिपतये नमो नमः। ओम उमापुत्राय देवाय सिद्धिबंध्याय ते नमः। पाद्यं ध्यान देवेश विघ्नराज नमस्ते। ईशपुत्र नमस्तुभ्यं नमो मूषकवाहनं गन्धं गृहाण देवेश सर्वसौख्यं विवर्धय। ओम दिव्यवस्त्रा दिव्यदेहा दिव्यमाला विभूषितः वस्त्रवस्त्रो महाभागः वरदो सन्तु मे सदा। धूपमाग्रापयामि नमो दीपं दर्शयामि नमो नैवेद्यम्। ओम नाभ्या आसीदन्तरिक्षगुं शेष्णोद्योः समवर्तत पदिभ्यां भूमिरिति सह श्रोत्रान् तथा लोकान् अकल्पयन्। ओम प्राणाय स्वापानाय स्वाउदानाय स्वासमानाय स्वा मध्ये मध्ये पानीयं मुखप्रक्षालनम् आचमनजलं समर्पयामि नमो नमः। एवं ध्यानं विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्दिताय नागाननाय सुतियाज्ञ विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। भक्तातिनाथ नासन पराय गणेश्वराय सर्वेश्वराय सुभदाय सुरेश्वराय विद्याधराय विकटाय च वामनाय भक्त प्रसन्न वरदाय नमो नमस्ते। गजाननं भूतगणादिसेवितं कपितजम्बो फलचारुभक्षणं उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वर पादपङ्कजम्। लंबोदर नमस्तुभ्यं सततं मोदकप्रिय निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ध्यानम् आवाहनं समर्पयामि नमो नमः। भगवती भगवती आदिशक्ति नमो नमः। अभिषेकं कर्मणि ओम हिरण्यवर्णां हरणीं सुवर्णां रजतस्त्रियां चंद्रां हिरण्यमयीं लक्ष्मीं जातवेदो महावह ताम आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं कामस्वपुरुषाणाम् अश्वपूर्वामृतमध्यामस्तिनाद प्रबोधिनी श्रियं देवीमुपहवे श्रीमां देवजगतां तां सुस्मितां हिरण्यप्रकारां भद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्भेष्टां पद्मवर्णां तामय्योपवे श्रियं महा चन्द्रा प्रभासां रसां ज्वलन्तीं श्रियं लोके देवी जुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मेन शतां त्वां वृणे। आदित्यवर्णे तपसोति जातो वनस्पतिस्तव वृक्षोति बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायास्य भायास्य लक्ष्मीः उपैतमां देवसखः कीर्तिश्चामणिनाथः प्रादुर्भूतोऽस्मि नाष्टेऽस्मिन् कीर्तिमिद्धं ददातु मे। क्षुद्विपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं च समृद्धिं च सर्वान् मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करेशनीं ईश्वरीं सर्वभूतानां तामय्योपवे श्रियं महा मनसा काममाकोतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्री श्रीतामिता कर्दमेन प्रजा भूत्वा मयि सम्भव कर्दमः। श्रियं वासय मे कुले मातरः पद्मालिनी आपसनं स्निग्धानि चिकलितावसमे गृहे निज देवी मातरं श्रियं वासय मे कुले। आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावह आद्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावह ताम आवह जातवेदो लक्ष्मीमर्पगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽसान् विन्देयं पुरुषानहं यो शुचि प्रियतो भूत्वा जुहुयादाजमनवहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत्। अमृताभिषेकोऽस्तु अमृताभिषेकोऽस्तु अमृताभिषेकोऽस्तु। तरङ्गत्वेन। हरे ओम महा वेग वेग ओम हरे ओम महा ओम भगवते नमो नमः। षोडशमातृकाभ्यां नमो नमः। ओम हरे ओम महा षोडशमातृका ओम गौरी नमः। ओम पद्माय नमः। ओम सचिये नमः। ओम मेराय नमः। ओम धृत्ये नमः। ओम धृत्ये नमः। ओम पुष्टे नमः। ओम मातरे नमः। ओम लोकमातरे नमः। ओम धृत्ये नमः। धृत्ये नमः। ओम गणेशाय नमः। ओम स्व आत्मनः कुलदेवताय नमो नमः। गणेशाय षोडशमातृकाभ्यां नमो नमः। ओम पाद्योर्पाद्यं समर्पयामि। हस्तयो अर्घ्यं समर्पयामि। मुखे आचमनं समर्पयामि। सर्वाङ्गीय स्नानजलं समर्पयामि। गन्धं समर्पयामि नमः। अक्षतं समर्पयामि नमः। पत्रं पुष्पं समर्पयामि। धूपमाघ्रापयामि। दीपं दर्शयामि। तदङ्गत्वेन ध्यानं कुर्यातः भगवती षोडशमातृकाभ्यां नमः। ब्रह्माणि कमलेन्दु सौम्यवदनं माहेश्वरी लीलया कौमारी रिपुदर्पनाशन करे चक्रायुधा वैष्णवी वाराही गणगोर गुर गुरुमुखे केन्द्रे च वज्रायुधा चामुण्डा गणनाथ रुद्र सहिता रक्षन्तु मे मातरा। मातंगी भुवनेश्वरी च बगला धूमावती भैरवी तारा छिन्न शिरोधरा भगवती श्यामा रमा सुंदरी। दातुं न प्रवन्दे वाञ्छितफलं यस्य प्रसादं विना तं वन्दे शिवरूपिणं निजगुरुं सर्वार्थसिद्धिप्रदं। श्रीकामरूपनिलयाम् अरविन्दवासां कालान्तरे ज्वलनरूपधरा भवानीं कालीतिनां सविवां गिरिराजपीठे तां कालिकां कलिहरां सततं भजामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरे नारायणी नमस्तुते। भगवती हरे प्रसीद प्रसीद माता जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परिमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वे प्रसन्ना विमुक्तिः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। भगवती षोडशमातृकाभ्यां नमो। ध्यानम् आवाहनार्थे समर्पयामि नमो नमः। संगत्वेन भगवान् सूर्यादीन् आरभ्य केतुपर्यन्तं नवग्रह दिव्ये नमो नमः। पाद्योर्पाद्यं समर्पयामि नमः। हस्तयोः अर्घ्यं समर्पयामि नमः। मुखे आचमनीयं समर्पयामि नमः। सर्वाङ्गीय स्नाने जलं समर्पयामि नमो नमः। वस्त्रं समर्पयामि नमः। दिव्यवस्त्रा दिव्यदेहा दिव्यमाला विभूषितः वस्त्र वस्त्रो महाभाग वरदोषन्तु मे सदा। नवग्रह दिव्ये नमो नमः। गन्धं गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषणि ईश्वरीं सर्वभूतानां तामयोपवे श्रियं मः। गन्धं समर्पयामि। अक्षतं समर्पयामि नमः। पत्रं पुष्पं समर्पयामि नमः। धूपमाग्रापयामि। दीपं दर्शयामि। नैवेद्यं दक्षिणां समर्पयामि नमो नमः। ॐ सूर्याय नमः। ॐ श्रां ह्रीं ह्रौं सौः सूर्याय नमः। ॐ श्रां ह्रीं ह्रौं सौः चन्द्रमसे नमः। ॐ क्रां क्रीं क्रों सौः भौमाय नमः। ॐ ह्रां ह्रीं ह्रौं सौः बुधवे नमः। ॐ क्रां क्रीं क्रों सौः गुरुवे नमः। ॐ ह्रां ह्रीं ह्रौं सौः शुक्राय नमः। ॐ ह्रां ह्रीं ह्रौं सौः सहस्राय नमः। ॐ ह्रां ह्रीं ह्रौं सौः रावे नमः। ॐ स्त्रां श्रीं श्रुं सौः केतवे नमः। सूर्यादिमादिभगेतुपर्यन्तं नवग्रहदेव्यै नमो नमः। ध्यायेतः ॐ हरिः ॐ मः। ॐ गणपति ब्रह्मा मुरारे त्रिपुरान्तकारी भानु ससे भूमि सुतो बुधस्य गुरु शतुकुरो शनिराहुकेतव सर्वे ग्रह शान्तिकरा भवन्तु। सूर्यं सौरमधन्दुरुच्चपदभिं सन्मङ्गलं मङ्गलम् सद्बुद्धिश्च बुधः गुरुश्च गुरुतां शुक्रं सुखं संसनिं राहुर्बाहुबलं करोतु विपुलं केतो कुलस्योन्नतिः। नित्यं प्रीतिकरा भवन्तु भवनः सर्वेऽनुकूलं गृह। सूर्यादिभरिभगेतुपर्यन्तं नवग्रहदिव्ये नमः। ध्यानम् आवाहनं समर्पयामि। भगवती दक्षिणकालिकाय नमो नमः। पाद्योर्पाद्यं समर्पयामि। हस्तु अर्घ्यं मुखे आत्मनं गादगन्धाक्षत पत्र पुष्प धूप दीप नैवेद्यं समर्पयामि नमो नमः। ध्यायेतः ॐ चक्रगदेषु चापपरिघाञ्छोलम्बुशोण्डिं शिरः शङ्खां सन्ददतीं करसिनयनां सर्वाङ्गभूषावृतां नीलास्माद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तु सविते हरो कमलजो हन्तुं मधुं कैटवम् अक्षस्रगपरशुं गदेषु कुलिशं पद्मां धनुष्कुण्डिकां दण्डं शक्तिमसिं सचर्मजलजं घण्टासुराभाजनं शूलं वाससुदर्शने च ददतीं हस्ते प्रसन्नाननां सवे सर्वविमर्दनीं यमहालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जधतिं कनान्तविलससीतां सुतुल्यप्रभां गौरी देयसमुद्भां जगतामाधारभूतामः पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यारिणीं श्रीमहाकाली महालक्ष्मी महादेवी नमः। ओम क्रीं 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 हों हों ह्रीं ह्रीं दक्षिणे कालिके। क्रीं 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 हों हों ह्रीं ह्रीं भगवते नमो नमः। जयन्ती मंगला काले भद्रकाले कपालिनी दुर्गा क्षमा शिवा रात्रे स्वाहा स्वरा नमोस्तुते। दश दश वदनं भूमिकां गायमानो। बंद है ना, बंद है। ओम श्री क्षेत्रपालाय नमो बम पदधारणाय बटुकाय ओम नमः शिवाय। क्षेत्रपालाय नमो नमः। सिद्धोदकजलं समर्पयामि नमः। क्षेत्रपालाय नमो नमः। पाद्यं समर्पयामि नमो। गन्धं समर्पयामि नमो। छां छिं छुं क्षेत्रपालाय नमो नमः। अक्षितं समर्पयामि नमो। छां छिं छुं क्षेत्रपालाय नमः। पत्रं पुष्पं समर्पयामि नमो। छां छिं छुं क्षेत्रपालाय नमः। कालभैरवाय नमो नमः। धूपमाघ्रापयामि दीपं दर्शयामि नैवेद्यम्। ओम नाभ्या आसीदन्तरिक्षगुं शीष्णो द्योः समवृतः पद्भ्यां भूमिसहस्रोत्रान्धा लोकान् कल्पयन्तः। नैवेद्यं नैवेद्यामि समर्पयामि। नैवेद्यान्तरे आत्मजलं समर्पयामि। ओम प्राणाय स्वाहा पानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्ये मध्ये पानीयं भुक्रालम् आत्मजलं नैवेद्यम् आत्मजलं समर्पयामि नमो नमः। ओम यम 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 यक्षरूपं दश दश वदनं भूमिकं पायमानं समसाम समसंहारमूर्तिं शिरमुकुटजटां शेखरं चन्द्रबिम्बं दम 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 दीर्घकायां विकृतनखमुखं चोर्धरो मम करालं पम्पां पम्पापनाशं प्रणमति सततं भैरवं क्षेत्रपालं रम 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 रक्तवर्णं कटितटतनुं तीक्ष्णदष्टाकरालं घम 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 घोष घोषं घग घग घटितं घज्जरं घोरनादम्। ओम ह्रीं भैरवो भूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञ क्षेत्रपालस्य क्षेत्रज्ञ क्षत्रियो विराट। ओम ह्रीं बम बटुकाय आपदधारणाय कुरु कुरु बटुकाय ह्रीं ओम छां छें छौं क्षेत्रपालाय नमः। ध्यानं समर्पयामि नमो नमः। भगवते नमः। जगज्जनने नमो नमः। ओम हरे ओम मः। वंदे देव उमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे सूर्यशशाङ्कवह्निनयनं वंदे मुकुन्दप्रियं वंदे भक्तजनां श्रियं च वरदं वंदे शिवं शङ्करम्। ओंकारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। वागर्थाविव संपृक्तो वागर्थ प्रतिपत्तये जगतः पितरो वंदे पार्वती परमेश्वरो। साम सदा शिवाय नमः। दुर्गादेव्यै नमः। सर्वदेवाय नमो नमः। स्व इष्टदेवाय कुलदेवाय नमो नमः। भगवती महाकालिकाय नमो नमः। सर्वमनोकामनां पूर्णगशे भगवते नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। श्री महाकाली महालक्ष्मी महासु छां छें छों छें छों छ क्षेत्रपालाय नमो नमः। अनया पूजया श्री महाकाली देवता प्रियंतां नमः। महारार्तिकं कुर्यात्। ओम हरे ओम महा अग्निज्वाला मालिन्ये नमः। जले ज्वाला थले ज्वाला ज्वाला गगनमण्डिते आकाश पाताले ज्वाला ज्वाला दिव्ये नमो नमः। ओम हरे ओम रघुं गवे प्रजननं असुरसवीरगुं आत्मगणगुं सतये आत्मधने प्रजाधने पशुधने लोकधन भयधने अग्निः प्रजां बहुलां मे करोत्वतनं पद्मासुदत्तः। ओम हरे ओम महा श्रीमद् अग्ने नमः। पाद्यं समर्पयामि नमः। गन्धं समर्पयामि नमः। अक्षतं समर्पयामि नमः। पत्रपुष्पं समर्पयामि नमः। आरातिक्यं कुर्यात्। ओम त्रिलोकाम्बा पारा वेदमणिया राससिधरा हरे ब्रह्मा रुद्रा प्रभति सुरवन्द्या सुखकरा विशाला कल्याणी सतत परमा नंद भसति कृपा पारावारा जयते जयता। शिवाय श्यामा काले कालाद्रिताभुजा ले सुरमणि नितं पादे गवस्त्र श्रावणे घटा श्रेहरवधु हे हो हलांको मुखाते विशा लारे पुहरा राणे रुद्राणि जय जय भवा हे भगवते हरे ब्रह्मा शिवे आते आते कशो पूजित हुए सदा सर्वे देवा एषा दिन दिन सेवन करे अहे माता काले सतत विमलं देव्य सुफले सदा ऐसे तेरे युगल चरण सबके दुख हरे। करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कायेन वाचा मनसा वा विद्यात्मना वा प्रकृतेषु वा करोमि अज्ञासकलस्तस्मिन् मां समर्पयामि। ॐ अरुणा करुणा तरंग साक्षी हृदपाशाङ्कुशभुजनापहस्ता अणिमार्देविरावृता मयूखे रहमि देव विभावे भवानि मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरे यद्पूजितं मया देवी परिपूर्णं तदास्तु मे। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखसम्पत्ते पुण्यहं तव दर्शन। ॐ यानि कानि च पापानि जन्मार्जन कृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां च पदे पदे। ॐ बोलो जगदम्बे मात के जय हो। भगवती सभी भक्तों की मनोरथ पूर्ण करे। जो भक्त देवधाम ऐप से जुड़े हुए हैं सबकी मनोरथ पूर्ण करे। आज सप्तमी अष्टमी सुपूर्ण तिथि पे आज इनका पूजन अभिषेक और षोडशोपचार पूजन संपन्न हुआ है और भगवती इनके घर में दीर्घायु और सभी कुटुंब परिवार भी अपने श्री चरणों का आशीर्वाद सभी पे बनाए रखे और भगवती ऐसा इनके कारोबार में करते रहें, अपनी दया दृष्टि सब पे बनाए रखे और बारंबार अपने श्री चरणों में बुलाए भगवती उनको और श्री चरणों के द्वारा अपने दर्शन देते रहें। बोलो जगदम्बे मात की जय हो। ओम महा ओम विष्णुर विष्णुर विष्णुः अद्य पुरविचारी संकल्पं कुर्यातः षष्ठे संवत्सरणा मध्ये कालयुक्तनाम्नि संवत्सरे सूर्य उत्तरायणे चंद्र दक्षिणायणे मासोत्तम मासे अश्विन मास उपलक्षितौ शुक्ल पक्षे अष्टम्यां सुपूर्णतिथौ अमुक गुरुवासुपलक्षितौ नाम नक्षत्र भवनाम करणे अमुक योगे मेघराशिरभ्यः मीन राशि प्रियंतकः विजय सिंह रावत नामनि दिव्यायः भारद्वाज गोत्रोत्पन्नोऽहं भोगम ये वाला भोगम भोगम आचमनीयजलं समर्पयामि नैवेद्यं नैवेद्यान्तये आचमनीयजलं समर्पयामि। अमुक शीतल कामत नामनि दिव्यायः अमुक वशिष्ठ मित्र कौडिन्य गोत्रोत्पन्नोऽहं भोगम भोगम सिंगारम विजय सिंह रावत नामनि दिव्याय भरद्वाज गोत्रोत्पन्नोऽहं सिंगारम अखिल पंकज छंगल भुजबल नामनि दिव्याय कश्यप गोत्रोत्पन्नोऽहं भोगम। भोगं सिंगारम। दो भोग हैं। नैवेद्यम नैवेद्यांते आचमनीयजलं समर्पयामि। ओम नाभ्या आशेदन्तरिक्षगुं सहिष्णो देवः समृततापतिम्यां भूमिदिशः श्रोता तथा लोकान् कल्पयन्नः। अखिल नामोऽहं सकुटुम्बस्य सपरिवारस्य नैकराशिरभ्यः मीनराशि पर्यन्तका अखिल मनोकामना हेतवे अन्न कामना धन कामना ऐश्वर्य कामना व्यापार कामना स्वास्थ्य कामना आरोग्य कामना हेतवे आकने डाकने जलचर गगनचर सर्वप्रथमनास्तवे आत्मरक्षा प्राणरक्षा स्त्री रक्षा पुत्र पौत्र संतति व्यापार पशु रक्षा वाहन रक्षा हेतवे तथागत्वेन नवग्रह देवतानुकूलता महाकाली संसिद्ध्यर्थं महाकाली महालक्ष्मी महासरस्वती आदौ गणपतिदेवता पूजन कर्माहं मम ब्राह्मण कश्यप गोत्रोत्पन्नोऽहं ब्राह्मण द्वारा महाकाली भोगं समर्पयामि। हे ओम अन्नपूर्णे सदापूर्णे शंकर प्राणवल्लभे ज्ञानवैराग्य सिद्ध्यर्थं भिक्षां देहि मा पार्वती। नैवेद्यं नैवेद्यांते आचमनीयजलं समर्पयामि। ओम प्राणाय स्वाहा अपानाय स्वाहा समानाय स्वाहा मध्ये मध्ये आचमनीयजलं समर्पयामि। हे ध्यायतः सब लोग भगवती का ध्यान करें। ओम या देवी खड्गहस्ता सकल जनपदं व्यापने विश्वदुर्गा श्यामांगे सकल पासां द्विजगणगणितं ब्रह्मदेहार्तवासां ज्ञानानां साधयन्तीं यद्गिरिगमनं ज्ञानदेव्या प्रबोधा सा देवी नवकोटिमूर्तिसहिता चण्डमुण्डा प्रचण्डा या देवी सर्वभूतेषु विद्यारूपेण संस्थितां नमः तस्यै नमः तस्यै नमः तस्यै नमो नमः। अब सभी लोग भगवान बद्रीनाथ जी का ध्यान करेंगे। ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनशेषं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वंदे विष्णु भयभयहरं सर्वलोकैकनाथं। ओम विष्णवे नमः। ओम विष्णवे नमः। ओम प्रविष्णवे नमः। ओम कंठ। सभी लोग भगवान केदारनाथ जी का ध्यान करें। कंठे यश्च विराजते गरलं गंगाजले मस्तके वामांगे गिरिराज राजतनया ध्याया भवानी स्तुते नंदे स्कंदगणादिनाथ सहिता श्री केदारनाथ प्रभो केदारांचल संस्थितो सततं कुर्या सदा वन्दितां तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ओम त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनात् मृत्योर्मुक्षीयमामृतात् सां सदाशिवाय नमः। अकारुकारेभ्यो नमः नमः। महाकाली नमः महालक्ष्मी महासरस्वती पराशक्ति राम्बिकाय आदौ गणपतिदेवताय नमो नमः। बोलो जगदम्बे मात की जय। हरे ओम ओम अपवित्र पवित्र वा सर्वस्तागतो व्याय स्मृत पुंडरीकाक्षय शिवाय विंद्रस्ते पुंडरीकाक्षयनाथो पुंडरीकाक्षयनाथो भगवान पुंडरीकाक्षयनाथो त्र्याचमताम केशवाय नमः नारायण नमः माधवाय नमः त्र्याचमताम अस्तर प्रक्षालितम अपसर्वन्तु ते भूता यवता भूसस्ता यवता विघ्नकर्तार्देन सन्तु शिवाज्ञा वक्रामन्त भूतानि पिशाचां सुबुदशो सर्वेषां रोदना पूजा कर्मं समारवेतः। ओम श्री आसनमन्द्रस्य मेरविष्टः शुक्लवशनाशनं शोधने विनियोगः लं पृथिवे नमः आधारस्य नमः कुर्मश्नाय नमः ओम पृथिवी यातितालुका देवी त्वं च धारय मा भद्रे पवित्रं कुशासनं मंगलं भगवान विष्णु मंगलं गणपतये मंगलं पुंडरीकाक्षाय भूयो भूपति मंगलं महा संकल्पं कुर्यातः। लकड़ी डाल दो लकड़ी। हरे ओम महासंकल्पं कुर्यातः। ओम विष्णुर विष्णुर विष्णुः तत्सत् नमः श्री पुराण पुरुषोत्तमाय विष्णुराज्ञः प्रवर्तमानस्य श्री ब्रह्मणो द्वितीयापराधे श्री श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशतिमे कलियुगे कल्पितं चरणे जम्बूद्वीपे भारतखंडे भारतवर्षे आर्यावर्तान्तर्गते हिमक्षेत्रे केदारखण्डे बद्रिकाश्रमे अलकनन्दा मन्दाकिन्योर्मध्ये ये स्थाने कालिकाक्षेत्रे षष्ठी संवत्सरणां मध्ये। कालयुक्त नाम्नि संवत्सरे सूर्य उत्तरायणे चंद्र दक्षिणायने मासोत्तम मासे अस्मिन् मासोपलक्षितौ शुक्लपक्षे अष्टम्यां सुपूर्णतिथौ अमुक गुरुवासोपलक्षितौ हस्तनाम नक्षत्रे नामनीकरणे अमुक योगे मेघ राशि रव्या मीन राशि प्र्यन्तका मनवांछित फल प्राप्त्यर्थ हेतवे सकुटुम्बस्य सपरिवारस्य देवधाम परिवारजनानां कुटुम्बजनानां परिवारजनानां मेघराशिरभ्यः मीनराशिपर्यन्तका अखिल अखिल नामोऽहं राशिगस्यः नानागोत्रोत्पन्नोऽहं नामोऽहं सकुटुम्बस्य सपरिवारस्य मेघराशिरभ्यः मीनराशिपर्यन्तका अखिल अखिल मनोकामना हेतवे अन्न कामना धन कामना ऐश्वर्य कामना व्यापार कामना स्वास्थ्य कामना आरोग्य कामना हेतवे हाकने डाकने जलचर गगनचर सर्वप्रथम नास्तवे आत्मरक्षा प्राणरक्षा स्त्री रक्षा पुत्र पौत्र संतति व्यापार पशु रक्षा वाहन रक्षार्थ हेतवे तदगत्वेन नवग्रह देवतानुकूलतः महाकाली संसिद्ध्यर्थम महाकाली महालक्ष्मी महासरस्वती आदौ गणपतिदेवता पूजन कर्माहं मम ब्राह्मण कश्यप गोत्रोत्पन्नोऽहं ब्राह्मण द्वारा अष्टम्यां पूजन कर्माहं करिष्ये तदगत्वेन नवदुर्गा पूजन कर्माहं करिष्ये तदगत्वेन सर्वकार्य सिद्ध्यर्थ हेतवे मनवांछित फल प्राप्त्यर्थ हेतवे महाकाली महालक्ष्मी महासरस्वती ओम हवन कर्माहं करिष्ये संकल्पं सिद्धिरस्तु। ओम गणानां त्वा गणपते गंगवामहे प्रियाणां त्वा प्रियपते गंगवामहे निधीनां त्वा निधिपते गंगवामहे वशोर्ममाहमजा निगर्भदमा त्वमजा श्रीगर्भदं महा निधिपति सहिताय श्रीमन्गणाधिपतये नमः। पादगन्धक्षत पत्रपुष्पं समर्पयामहे। ओम क्रीं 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 हुं हुं दक्षिणे कालिके क्रीं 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 हुं हुं स्वाहा। ओम क्रीं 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 हुं हुं हिलेले दक्षिणे कालिके क्रीं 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 हुं हुं स्वाहा। ओम क्रीं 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 हुं हुं हिलेले दक्षिणे कालिके क्रीं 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 हुं हुं हिलेले स्वाहा। ओम क्रीं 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 हुं हुं हिलेले दक्षिणे कालिके क्रीं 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 हुं हुं हिलेले स्वाहा। ओम क्रीं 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 हुं हुं हिलेले दक्षिणे कालिके क्रीं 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 हुं हुं हिलेले स्वाहा। ओम क्रीं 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 हुं हुं हिलेले दक्षिणे कालिके क्रीं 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 हुं हुं हिलेले स्वाहा। ओम क्रीं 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 हुं हुं हिलेले दक्षिणे कालिके क्रीं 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 हुं हुं हिलेले स्वाहा। ओम द्योः शांति अंतरिक्षगुं शांति पृथिवी शांतिरावः शांतिरौषधयः शांति वनस्पतयः शांति विश्वे देवाः शांति ब्रह्म शांति सर्वगुं शांतिः शांतिरेव शांतिः श्यामा शांतिरेधिः। और हे ओम महाध्यायतः ओम या स्वयं सुगतनां भवनेषु लक्ष्मी पापात्मनां हृदनां हृदयेषु बुद्धे शरदा सुतां कुलजन प्रवश्य लज्जः तां तां सुपरिपालय देवि विश्वं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगतां सुखसम्पत्तैः पुण्यहं तव दर्शनात् मन्त्रपुष्पाञ्जलिं समर्पयामि। ओम बम बटुकाय अपद्वाणाय कुरकुर बटुकाय स्वाहा। ओम रिम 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 बटुकाय अपद्वाणाय कुरकुर बटुकाय स्वाहा। ओम क्रीं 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 हों हों ले ले दक्षिणे कालिके क्रीं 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 हों हों ले स्वाहा। ओम क्रीं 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 हों हों ले ले दक्षिणे कालिके क्रीं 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 हों हों ले ले स्वाहा। ओम क्रीं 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 हों हों ले ले दक्षिणे कालिके क्रीं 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 हों हों ले ले स्वाहा। ओम क्रीं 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 हों हों ले ले दक्षिणे कालिके क्रीं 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 हों हों ले स्वाहा। ओम ह्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। हरे ओम ओम क्रीं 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 हों हों ले ले स्वाहा। ओम ह्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं क्रीं हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम द्यौः शांति अंतरिक्षं शांति पृथिवी शांतिरापः शांतिरौषधयः शांति वनस्पतयः शांति विश्वे देवाः शांति ब्रह्म शांति सर्वगुं शांति शांतिरेव शांतिः क्षमा शांतिरेधिः। अरे वो ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हों हों ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ द्यौः शान्ति अन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोगदय शान्ति वनस्पतयः शान्ति विश्वे देवाः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा। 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 ये पैदल बेटे जाते, फोन ही नहीं, फोन इधर इधर रख दो थोड़ा। हाँ अभी अच्छा आग ताजा ना हो। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे स्वाहा। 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 ॐ द्याः शान्ति अन्तरिक्ष ॐ शान्ति पृथिवी शान्तिरापः शान्तिरौषधः शान्तिवनस्पतयः शान्ति विश्वे देवाः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ अच्छा। ॐ ध्यायतः ॐ खड्गं चक्रगदैः चापबलिगां शूलं शुण्डिं शिराय शङ्खं संशयदिं करेशनयनां सर्वाङ्गभूषावितां नीलाश्मादतिपाशवासजकां शैवै महाकालिकां यामस्तो च पिते हरौ कमलजोऽहं तुं मधुं कैटभम् अक्षैर्षिपर्शं गदैः क्लेशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं चर्वजं घण्टाशुरावाजिनं शूलं पातु सुदर्शने च दयतिं हस्तैः पिशन्नामः शिवै शरीरमर्दनीं महालक्ष्मीशरोजस्कृतां मन्त्रपुष्पाञ्जलिं समर्पयामि। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ओम क्रीं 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 हौं हौं ह्रीं ह्रीं स्वाहा। ग्रह शांति अंतरिक्ष शांति पृथिवी शांतिरापः ध्यायेतः। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय शशियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्। समकेशैकदन्तश्च कपिलो गजगणकः लम्बोदरश्च विघ्नो विघ्ननाशो विनायकः धूम्रकेतुगणाध्यक्षो बालचन्द्रो गजाननः। द्वादशेतानि नामानि अपठे श्रीराजभेद विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे व विघ्नदशे न जायते। शुक्लां ब्रह्मं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभिसिद्ध्यर्थसिद्ध्यर्थं पूजितो यशुराश्रये सर्वविघ्नहरे तस्मिन् श्रीमन्गणाधिपतये नमो नमः। यदि श्रीमन्गणाधिपतये नमो नमः। पादगन्धक्षतपत्रपुष्पं समर्पयामि। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ओम महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। पूर्णमिदं पूर्णमुदच्यते पूर्णश्च पूर्णमादाय पूर्णमेव वशिष्यते। पादन्ते समर्पयामि एष गन्धं समर्पयामि तानि स्थानि मानि पुष्पाणि समर्पयामि। नमो नमः। कर्मसाक्षिणि दीपनाथ भैरवाय नमः। पूर्णाहुति होमे विनियोगः। ॐ जयन्ती मंगला काली भद्रकाली दुर्गा क्षमा शिवा धात्री सह सुधा नमस्ते। जय त्वं देवी चामुण्डे जय भूतातिहारिणी जय सर्वते देवी कालरात्रि नमस्ते। ओम जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमस्ते। पूर्णाहुति नमस्ते नमो नमः। ॐ देवी प्रपन्नाति हरे प्रसीदा प्रसीद माता जगदोऽखिलस्य प्रसीद विश्वेश्वर पाहि विश्वं त्वमेश्वरी देवी चराचरस्य। बोलो यज्ञ पुरुष भगवान की जय जयकार हो। ॐ क्षेत्रपालाय नमः, बम बटुकाय नमः, पद्गणाय नमः, कुरुकुर बटुकाय नमः, क्षेत्राधिपतये नमो नमः, क्रीं कालिकाय नमः। ॐ बटुक भैरवाय विद्महे कालीपुत्राय धीमहि तन्नो भैरव प्रचोदयात्। ॐ छां छें छुं क्षेत्रपालाय नमो नमः, जटाबलिये नमः, क्रीं कालिकाय नमो नमः। ओ भो क्षेत्रपालाय नमः, भक्ष भक्ष। भगवती सभी भक्तजनों की मनोरथ पूर्ण करें। जो सब भक्त देवधाम चैनल के माध्यम से जुड़े हैं, सभी की मनोरथ पूर्ण करे भगवान यज्ञ पुरुष भगवान। सभी के घरों में रिद्धि बुद्धि और मंगलमय कार्य करें और बारंबार ऐसे ही नित्य पूजा पाठ हवन जप तप कराते रहें। सभी लोगों को भगवान महाकाली महालक्ष्मी महासरस्वती की ओर से जय श्री महाकाली के जय महाकाली, जय महाकाली, जय महाकाली। भगवती सभी के कार्य संपन्न करें। जय महाकाली। जय श्री महाकाली के जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमां शिवा धात्री स्वाहा सुधा नमस्ते। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चंद्रघंटेति कुष्मांडे चतुर्थकं पंचमं स्कंदमातेति षष्ठं कात्यायनी च सप्तमं कालरात्रेति महागौरी षष्ठमं नवमं सिद्धिदात्री च नव दुर्गा प्रकृतिता। नव दुर्गा नवरात्रों के सुवर्ण तिथि पे देवधाम चैनल के माध्यम से आज अष्टमी के पावन दिन पे महाकाली का पूजन किया गया है। तो इस जो काली मठ जो यहाँ का माध्यम है वो इस प्रकार से है कि रक्त बीज वदे देवी चंडमुंड विनाशिनी रूपम देहि जयम देहि यशो देहि दिशो जयि। महाकाली महालक्ष्मी और माँ सरस्वती तीनों देवियों ने यहाँ पे रक्त बीज और चंडमुंड दैत्य का वध किया है। उसके पश्चात इस स्थान में तीनों देवियां जो हैं रौद्र रूप में विराजमान हैं। हाथ में खड्ग, चक्र, त्रिशूल और शंख लेके विराजमान हैं। उसके पश्चात यहाँ पे जब माता ने रक्त बीज का वध किया, उसके पश्चात माता का जो शरीर है वो अंदर इस कुंड के अंदर विराजमान है। तो पूरे भारतवर्ष में एक लौता ऐसा कुंड है जहाँ पे महाकाली विराजमान हुई है, वो भी पूरे हाथ में खड्ग, चक्र, त्रिशूल लेके इस कुंड में समाई है। तो ये 52 सिद्ध पीठों में एक सिद्ध पीठ माना जाता है और उत्तर भारत का सबसे बड़ा तांत्रिक पीठ भी माना जाता है काली का, जहाँ पे तंत्र, मंत्र और यंत्र तीनों शक्तियों का पूजन किया जाता है। क्योंकि जो तीनों शक्तियाँ यहाँ पे विराजमान हैं वह यहाँ पे रौद्र रूप में विराजमान है, हाथ में खड्ग, चक्र, त्रिशूल लिए विराजमान है। उसके पश्चात यहाँ पे माता का विशेष पर्व जो होता है वो कालरात्रि और अष्टमी सिद्धदात्री का होता है। उसके पश्चात यहाँ पे विशेष पूजन किया जाता है। कालरात्रि, महारात्रि और मोहरात्रि, तीन रात्रि ऐसी विशेष रात्रियाँ होती हैं जिनमें आप पूजा पाठ जप तप करने से ज्ञान प्राप्त कर सकते हैं और दुख दारिद्र्य दूर कर सकते हैं, सिद्धि प्राप्त कर सकते हैं इस स्थानों में। तो उसके पश्चात जो कालरात्रि है वो काली का हो गया, मोहरात्रि हो गया आपका जन्माष्टमी, और महारात्रि हो गया शिवरात्रि। इस तीन पर्वों पे पूजन पाठ जप तप करने से आप पुण्य के भागी होते हैं। इसी के साथ देवधाम चैनल के साथ जुड़े रहिए और पूजा पाठ करते रहिए। जय श्री महाकाली के जय महाकाली, जय महाकाली, जय।